तं त्रोटकं वार्तिकं वकारमन्यम् अस्मात् गुरुन् सन्तमातनां नमोऽस्मि श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भागवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तं पुनः पुनः यद्वारे निखिला नीलिं पफरिषद्सिद्धिविद्यते निशं श्रीमत्श्रीलसितः जगद्गुरु पदं नत्वात्मतृप्तिगतः लोकाज्ञानपयोदपाटन दुरस्थिरङ्गरं शर्मदकं ब्रह्मानंद सरस्वती गुरुवरं ध्यानामि ज्योतिमयम् आवाहनं समर्पयामि श्री गुरुचरण कमलेभ्यो नमः आसनं समर्पयामि श्री गुरुचरण कमलेभ्यो नमः स्नानं समर्पयामि श्री गुरुचरण कमलेभ्यो नमः वस्त्रं समर्पयामि श्री गुरुचरण कमलेभ्यो नमः चंदनं समर्पयामि श्री गुरुचरण कमलेभ्यो नमः अचितान् समर्पयामि श्री गुरुचरण कमलेभ्यो नमः पुष्पं समर्पयामि श्री गुरुचरण कमलेभ्यो नमः अथ ध्यानम् गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ज्ञानगम्यं वन्दे विष्णुं भवभवहरं सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवस्त्रस्थलकौस्तुभस्त्रियं नमामि विष्णु